नमोद्विवराजति ओम गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुर्ब्रह्मा गुरुर्विष्णुः अखण्डमण्डलाकारं व्यापयेन चराचरं तत्त्वमसिद्धयेन तस्मै श्री गुरुवे नमः ओम सुखदां ब्रह्मविदारसार परमां आद्यान्तरव्यापिनीं एकाभूतधारिणीं भयनां कालानकालाः हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे परमेश्वरीं भगवतीं बुद्धिप्रदां साधनाम् ॐ मुदाकराटभोजकं सदा विभुक्तिसाधकं कलाधरावतं जगं विलासिलोकरञ्जकं अनायकैकनायकं विलासिदेवदैत्यकं नतासुभासुनाशकं नमामितं विनायकं नचेतरातिभीकरं नवोदितार्थभास्वरं नमस्सुरारिनिर्वरं नकारिकापदुत्तरं सुरेश्वरं निधेश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमासरे परात्परं निरन्तरं समस्तलोकशङ्करं निहस्तदैत्यपुण्डरं कलेतरोदरं वरं करे भवक्रमस्करं कृपाकरं क्षमाकरं गुणाकरं यशस्करं नमस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमाजनैश्चिरन्तनोऽतिभाजनं पुरारिपूर्णनन्दनं सुरारिकर्मचर्वणं प्रपञ्चनाथभीषणं रञ्जनादिभूषणं कपोलदानवारणं पदे पुराणवारणं कान्तकान्तदन्तकान्तिमन्तकान्तकाम्पदम् अचिन्तरूपमन्तहीनमन्तराय चिन्तनं चिदन्तरे निरन्तरं वसन्तमेव योगिनः कृतार्थदन्तमेव तं विचिन्तयां सन्ततम् गणेश पञ्चरत्नमादरेण योगिनः प्रकायति प्रभातके हृदि स्मरन् गणेश्वरम् उदोगतां सुसाहितेन्दुपुत्रकं समायुतायुरष्टभूति मद्युगैति